शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे। अस्य श्री महागणपति सहस्रनाम स्तोत्रमाला मन्त्रस्य गणेश ऋषिः महागणपतिर्देवता नानाविधानि छन्दांसि हुमिति बीजं तुङ्गमिति शक्तिः स्वाहा शक्तिरिति कीलकम्। श्री महागणपति प्रसाद सिद्ध्यर्थे सहस्रनाम स्तोत्र पाठे विनियोगः। ध्यानम् गजवदनमचिन्त्यं तीक्ष्णदंष्ट्रं त्रिनेत्रम् बृहदुदरमशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुरेशम् पशुपतिसुतमीशं विघ्नराजं नमामि। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोदानन्दो सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुः लम्बकर्णो महाबलः नन्दनालम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो धीरः शूरो वरप्रदः महागणपतिर्बुद्धिप्रियो क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षो उमापुत्रो घणासनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रदः सिद्धिपतिः सिद्धिः सिद्धिविनायकः विघ्नोत्तुङ्गभुजो सिंहवाहनो मोहिनीप्रियः कटिकण्ठो राजपुत्रः सकलः संमितामितः कूष्माण्डगणसम्भूतः दुर्जयो धूर्जयो जयः भूपतिर्भुवनेशश्च भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखः विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्राह्मणस्पतिः ज्येष्ठराजो निधिपतिर्निधिप्रियः पतिप्रियः हिरण्मयपुरान्तस्थो सूर्यमण्डलमध्यगः कराहतिध्वस्थः सिन्धुः सलिलो पूषदन्तभित् उमाङ्गकेळिकुतुकी मुक्तिदः कुलपालकः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यः ददृश्य श्रीः पादाहत्याजितक्षितः सद्यो जातः स्वर्णभुजो मेखली दुर्निमित्तः हृत् दुःस्वप्नहृत्प्रहसनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खड्गधरो खण्डेन्दुकृतशेखरः चित्राङ्कश्यामदसनो फालचन्द्रश्चतुर्भुजः योगाधिपो तारकस्थो पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गणपतिस्त्वजी देवदेवः स्मर प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नबलाहकः वराहवदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपज्ञः शम्भुहास्यभूः
शम्भुतेजस्वी वासोकहारी गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूः स्वध्वनि भवः यज्ञकायो महानादो गिरिवश्य शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्ध्ना कुकुप्श्रुतिः ब्रह्माण्डकुम्भः चित्वोमफालः सत्यशिरोरुरः जगज्जन्मलयोन्मेष निमेषोऽज्ञर्कसोमदृक् गिरीन्द्रैकरदो धर्मिष्ठो नाम बृंहितः ग्रहक्षदसनो वाणी जिह्वो वासवनासिकः कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलिको तारकानकः भ्रूमध्यः संस्थितकरो ब्रह्मविद्यामदोत्कटः व्योमनाभः श्रीहृदयो मेरुपृष्ठोर्णवोदरः कुक्षिस्थयक्षगन्धर्व रक्षः किन्नरमानुषः पृथ्वीकटिः सृष्टिलिङ्गः शैलो रोदक्रजानुकः पातालजङ्घे मुनिपत्कालाङ्गुष्ठः त्रयीतनुः ज्योतिर्मण्डललाङ्गूलः हृदयालाननिश्चलः हृत्पद्मकर्णिकाशाली वियत्केळिसुरोरुहः सद्भक्तध्याननिगलो पूजावारिनिवारितः प्रतापे काश्यपसुतो गणको विटपी बली यशस्वी धार्मिकस्पोजा प्रमथः प्रमथेश्वरः चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोद्धृतपदज्वालिनी मौलिलालितः नन्दानन्दितपीठश्रीः भोगदाभूषितासनः सकामदायिनी पीठः स्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नः सत्या नित्यवतंसितः सविज्ञनाशिनी पीठः सर्वशक्त्यम्बुजालयः लिपिपद्मासनाधारो वह्निधामत्रयालयः उन्नतप्रपदो गूढगुल्फः संवृतपाष्णिकः पीनजङ्गः श्लिष्टजानुः स्थूलो रूपोन्नमत्कटिः निम्ननाभिः स्थूलकुक्षिः पीनवक्षाः बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामरदः तुङ्गदक्षदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः स्तम्भकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटको सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धो सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः श्वेतश्वेताम्बरधरो श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरवीजितः सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः सर्वाभरणभूषाढ्य सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्य सर्वकारणकारणः सर्वदैककरः साङ्घ्ये बीजपूरगदाधरः इक्षुचापधरः शूली चक्रपाणि सरोजभृत् पासे धृतोत्पलशाली मञ्जरे भृत्स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान्मुग्धरायुधः पूर्णपात्रीकम्बुधरो विधूतारिसमूहकः मातुलुङ्गधरो चूतकलिकाधृत्कुठारवान् पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः
भारती सुन्दरी नाथो विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोहरः रमा रमेश पूर्वाङ्गो दक्षिणो मामहेश्वरः महीवराह वामाङ्गरतिकन्दर्प पश्चिमः आमोदमोदजननः सप्रमोदप्रमोदनः समेधितः समृद्धश्रीः बुद्धिसिद्धिप्रवर्तकः दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः मदनावत्याश्रिताङ्घ्रिः कृतवैमुख्यदुर्मुखः विघ्नसम्पल्लतोपज्ञो सदोन्निद्रमदद्रवः विघ्नकृन्निघ्नचरणो द्राविणी शक्तिसत्कृतः तीव्रा प्रसन्ननयनो ज्वालिनी पालनैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः वसुधारामनो मोद महाशङ्खनिधिप्रभुः नमद्वसुमती मौळी महापद्मनिधिप्रभुः सर्वसद्गुरुसंसेव्यः शोचिष्केशः हृदाश्रयः ईशानमूर्धा देवेन्द्रशिखः पवननन्दनः उग्रः प्रत्यग्रनयनो दिव्यास्त्राणां प्रयोगवान् ऐरावतादि सर्वासा वारणावरणप्रियः वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जय परिवारो विजया विजयावहः अजिताचितपादाब्जो नित्यावतंसितः विलासिनी कृतोल्लासः शौण्डी सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलः इच्छाशक्ति ज्ञानशक्ति क्रियाशक्तिनिषेवितः सुभगा संश्रितपदो ललिताश्रयः कामिनी कामनः कामः माननी केळिलालितः सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरेश्वरः नलिनी कामुको वामा रामा ज्येष्ठा मनोरमः रौद्री मुद्रितपादाब्जो हुम्बीजस्तुङ्गशक्तिकः विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः अमृताब्धिकृतावासो मदघूर्णितलोचनः उच्चिष्ठगणेशो गणनायकः सर्वकालिकसंसिद्धिः नित्यशैव दिगम्बरः अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः अनाविलो प्रतिरथो अच्युतो अमृताक्षरः अप्रतर्क्योक्षयो जय्यो अनाथश्च अनामयः अमोघसिद्धिरद्वैतो अघोरो प्रतिमाननः अनाकारोऽभिभूम्यग्निबलज्ञो व्यक्तलक्षणः आधारपीठाधाराधेयवर्जितः आखुवाहनकेत्वासा पूरकाखुमहारणः इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः इक्षुचापातिरेकश्रीः इक्षुचापनिषेवितः इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः इन्दीवरदलश्यामः इन्दुमण्डलनिर्मलः इन्द्रप्रिया इडा भागा इडा धाम्नेन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतीप्सितः ईशानमौळिरीशाना ईशानसुत ईशगः ईषणत्रयकल्पान्तः ईहामात्रविवर्जितः उपेन्द्र उडुभृन्मौळिरुडेरकबलिप्रियः उन्नतानन उत्तुङ्गा उदरस्त्रिदशाग्रणीः पूज्यस्मानुज्ज्वलतनुः पोहदुरासदः ऋग्यजुस्सामसम्भूति बुद्धिसिद्धिप्रवर्तकः ऋजुचित्तैकसुलभो ऋणत्रयविमोचनः स्वभक्तविघ्ननाशश्चासुरद्विच्छक्तिलोपकृत्
मुखाचानाविलुप्तश्रीः लूता विस्फोटनाशनः एकारपीठमध्यस्था एकपादकृतासनः एजिताखिलदैत्यश्रीरेजिताखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्या ऐहिकामुष्मिकप्रदः ऐरं मदसमोन्मेषा ऐरावतनिभाननः ओङ्कारवाच्य ओङ्कारा ओजस्वानौषधीपतिः औदार्यनिधिरौद्धत्याधुर्य औन्नत्यविग्रहः सुरनागानामङ्कुशः सुरविद्विषमङ्कुशः अहः समस्तविसर्गान्तपादेषु परिकीर्तितः कमण्डलुधरः कल्पः कपर्ती कलभाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कदम्बगोलकाकारो कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कथको कटिसूत्रभृत् खर्वः खड्गप्रियो खड्गी खतान्तस्थः खनिर्मलः खल्वाटशृङ्गनिलयो खट्वाङ्गी खदुरासदः गणाढ्यो गहनो गम्यो गद्यपद्यसुधार्णवः गद्यगानप्रियो गज्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुहागमनिरूपितः गुहासयो गुहाब्धिस्थो गुरुगम्यो गुरुर्गुरुः घण्टाघर्घरिकामाली घण्टकुम्भो घटोदरः चण्डश्चण्डीश्वरश्चण्डी चण्डेशश्चण्डविक्रमः चराचरपिता चिन्तामणिचर्वणलालसः छन्दश्छन्दो वपुश्छन्दो दुर्लक्ष्यो छन्दविग्रहः जगद्योनिजगत्साक्षी जगदीशो जगन्मयः जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः झुलज्झलोल्लसत्ताना झुङ्कारी भ्रमराकुलः टङ्कारस्पारसम्रावष्टङ्कारमणिनूपुरः ठित्वयी पल्लवान्तस्थः सर्वमन्त्रैकसिद्धितः डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः धक्कानिनादमुदितो ढौको ढुण्ढिविनायकः तत्त्वानां परमस्तत्त्वज्ञेयो तत्त्वनिरूपितः तारकान्तरसंस्थानस्तारकस्तारकान्तकः स्थाणुस्थाणुप्रियस्थाता स्थावरो जङ्गमो जगत् दक्षयज्ञप्रमथनो दाता दानवमोहनः दयावान् दिव्यविभवो दण्डहृद्दण्डनायकः दन्तप्रभिन्नाभ्रमालो दैत्यवारणदारणः दंष्ट्रालग्नद्विपघटो देवात्थनृगजाकृतिः धनधान्यपतिर्धन्यो धनदो धरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानो ध्यानपरायणः नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदः परात्परः पशुपतिः पूर्णमोदकसारवान् पूर्णानन्दो परानन्दो पुराणपुरुषोत्तमः पद्मप्रसन्ननयनो प्रणताज्ञानमोचनः प्रमाणप्रत्ययातीतो प्रणतात्तिनिवारणः फलहस्तो फनिपतिः फेत्कारफनितप्रियः बाणाचिताङ्घ्रियुगलो बाणकेळिकुतूहली ब्रह्मा ब्रह्माचितपदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः बृहन्नादाग्र्यचीत्कारो ब्रह्माण्डावलिमेखलः भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्रे मदमत्तमनोरमः मेखलावान् मन्दगतिः मतिमत्कमलेक्षणः महाबलो महावीरो महाप्राणो